ఓం శివహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ శ్రీమాత్ర నమ హనుమత్ స్తోత్రం జై భజరంగబలి హనుమంతుని గురించి ఆయన మహిమలను గురించి ఎంత చెప్పినా తక్కువే చిరంజీవిగా ఆ స్వామి మన మధ్యనే ఉంటాడు శ్రీరామ పేరు తలవగానే హనుమ ముందుగా స్పందిస్తాడు హనుమ స్తోత్రం ఏది పఠించినా లేదా విన్నా గ్రహపీడ రోగ రోగభయం ఉండదు త్రిసంధ్యలలో పఠిస్తే కోరిన కోరికలు తీరుతాయి సంకట సమయాల్లో మన వెంటనే ఉంటాడని కూడా పెద్దలు అంటారు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు పాత్రలు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ హనుమత్ స్తోత్రం నమో హనుమత్యం नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनाथाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणस्य कुलच्छेदकारिणे ते नमो नमः मेघनादमखध्वंसकारिणे ते नमो नमः अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय ह्याकाशोदरगामिने वनपालशिरच्छेदलङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्तिघातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः प्राणदाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्रज्ञाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे का परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधराय च रिपुमाय विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थिताय रक्षो भूतवदार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरथाय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यधघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्रमस्सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किला बुबुकोच्चारा घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहारसन्तृप्ताय विशेषतः से महार्णवशिलाबद्धा सेतुबन्धाय ते नमः वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याधौ विशेषतावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसंप्लवे पटे स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् अवाप्नोति नात्र कार्याविचारणा विभीषणकृतं स्तोत्रं तार्क्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वैसिद्धयस्तत्करे स्थिताः इति श्रीसुदर्शनसंहितायां विभीषणगरुडसंवादे विभीषणप्रोक्तसन्मत्स्तोत्रं यदक्षरपदभ्रष्टं मात्राहीनं हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवानारायण नमोऽस्तु ते सर्वं श्रीकृष्णार्पणमस्तु